Jai Shri Krishna. The 31st Dashakam is composed in the Vrittam called Mandakranta. It contains 17 letters in each pada. प्रीत्या दैत्यस्तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन् अजितरचयन् अञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितं विप्रसूनो वद त्वं वित्तं भक्तं भवनमवनीं वापि सर्वं प्रदास्ये तामक्षीणां बलिगिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासिथ त्वं सर्वं देहीति तु निगदिते कस्य हास्यं न वा स्यात् विश्वेशम्भां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणुकिममुनेत्यालपत्वां सधृप्यन् यस्मादर्पात्रिपदपरिपूर्त्यक्ष्मः क्षेपवादान् बन्धं चासावगमदतदर्होऽपि गाढोपशान्त्यै पादत्रय्या यदि न मुदितो विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते धातुकामेथतोऽयम् दैत्याचार्यस्तव खलु परीक्षार्थिनः प्रेरणातं मामाधेयं हरिरयमिति व्यक्तमेवाभभाषे याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशप्तोऽपि दैत्यः विन्द्यावल्या निजदयितया दत्तपादाद्यतुभ्यं चित्रं चित्रं सकलमपि सः प्रार्पयत्तोयपूर्वम् निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाणे मुमुचुऋषयः सामराः पुष्पवर्षम् दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृधदवधीकृत्य विश्वाण्डभाण्डम् त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डीतो यैरसि च दपुनात्यज्जलं विश्वलोकान् हर्षोत्कर्षात् बहुननृते खेचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली तावद्धैत्या स्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैर्भवदनुचरैः सङ्घता भङ्गमापन् कालात्मायं वसति पुरतो यद्वशात् प्राग्जिता स्मः किं वो युद्धैरिति बलिगिरा तेथ पातालमापुः पाशैर्बद्धं बतगपतिना दैत्यमुच्चैरवादीः तार्तीयीकं दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् इत्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन् अस्तवीत्वां दर्पोच्चित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्ते स्तुत्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भजस पुनरित्यन्वगृह्णा बलिं तं विप्रैः सन्तानितमकवरः पाहि वातालयेश. Thanks for watching. Let's continue the spiritual journey. Jai Shri Krishna.